पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल् मंगा, पद्मनाभ प्रिया अलमेल् मंगा, पद्मोद्भवा पाहि अलमेल् मंगा, पद्मालया पाहि अलमेल् मंगा। ఓం నమో అల్మేల్ మంగాంబాయై నమో నమః. శుభోదయం. సుఖాన్ని కలిగించేటువంటి శ్రీ క్రోధినామ సంవత్సరం, దక్షిణాయనం, హేమంత ఋతువు, మార్గశిర మాసం, కృష్ణపక్షంలో నవమి తిథిపూర్వకంగా సాగుతూ ఉండేటువంటి మంగళవారం నాడు అదిగో అద్భుతమైన జయాన్ని కలిగించేటువంటి జయవారంగా అమ్మవారు తమ అనుగ్రహంతో సమస్త విశ్వాన్ని కూడా ఆశీర్వదిస్తూ అనేక ప్రాంతాల నుంచి కదలి వచ్చిన భక్తులందరి యొక్క భక్త సంకల్పాన్ని స్వీకరించి అదిగో తమ నిత్య తిరుకల్యాణ విశేషాన్ని తిరుకల్యాణ మండపంలో నిర్వహించుకుంటూ ఉన్నటువంటి శుభక్షణాలు. శుద్ధలక్ష్మ్యై బుద్ధిలక్ష్మ్యై వరలక్ష్మ్యై నమో నమః. నమస్తే సౌభాగ్యలక్ష్మ్యై మహాలక్ష్మ్యై నమో నమః. అమ్మవారు అన్ని విధాలైనటువంటి సౌభాగ్యాలను నిరంతరం కోరుతుండేటువంటి తమ భక్తులకు కలిగించేటట్టుగా అదిగో చక్కని స్వర్ణ సింహాసనం మీద సమస్త ఆభరణ ఉపేతయై సౌభాగ్యలక్ష్మిగా ఆశీర్వదిస్తున్నారు. పరమాత్మకు చక్కగా 5 లక్షణాలు చెబుతుంది శాస్త్రం. ఏమంటే శుద్ధం, బుద్ధం, ముక్తం, సర్వజ్ఞం, సర్వశక్తిమత్వం అని పరమాత్మ యొక్క లక్షణాలు 5. పరమాత్మ అతీంద్రియుడు, అంటే మన కన్నులకు కానీ జ్ఞానేంద్రియాలను పడే కన్ను, ముక్కు, చెవు, నాలుక, చర్మం అనే జ్ఞానేంద్రియాలకు కానీ వాక్, పాణి, పాద, పాయు, ఉపస్థలనని చెప్పబడేటువంటి కాళ్ళు, చేతులు, అలాగే నోరు, మలమూత్ర విసర్జన ద్వారాత్మకమైనటువంటి కర్మేంద్రియాలు, కర్మలు సాగించే ఇంద్రియాలు. ఈ కర్మేంద్రియాల చేత కానీ జ్ఞానేంద్రియాల చేత కానీ కర్మేంద్రియాలకు ఆధారభూతమైనటువంటి ప్రాణం చేత కానీ జ్ఞానేంద్రియాలకు ఆధారభూతమైన మనస్సు చేత కానీ తెలియబడేవాడు కాడని చెబుతుంది. అటువంటి ఆత్మానం పుడతే సదా తేన సహస్రధారేణ పావమాన్యః పునంతు మా ప్రాజాపత్యం పవిత్రం శతోద్యామగం హిరణ్మయం తేన బ్రహ్మవిదో వయం పూతం బ్రహ్మ పునీమహే ఇంద్రస్సు నీతి సహమా పునాతు సోమస్వస్త్యా వరుణః సమీచ్య యమో రాజా ప్రమృణాభిః పునాతు మా జాతవేదామోర్జయంత్యా పునాతు భూర్భువః సువః తచ్చంయోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వం జిగాతు భేషజం షన్నో అస్తు ద్విపదే షంచతుష్పదే. ఓం శాంతి శాంతి శాంతి. उपदधातीत्युपादधाति तस्मात् सर्पान् ऋतून् अन्विति वायुः एति वरीवर्ति
वृष्टिसनीरिति वृष्टिसनीः उपेति दधाति वृष्टिम् एव अवेति रुन्धे यत् एकधेत्येकाधा उपदध्यादित्युपदध्यात् एकं ऋतुं परिषेत् अनुपरिहारमित्यनुपरिहारं साधयति तस्मात् सर्वान् ऋतून् परिषति यत् प्राणभृत इति प्राणभृतः उपधायेत्युपाधाय वृष्टिसनीरिति वृष्टिसनीः उपदधातीत्युपदधाति तस्मात् वायुप्रच्युतेति वायुप्रच्युत आदिवः वृष्टिः ईर्ते पशवः वै खलु वै पशवः नाना अव्रता इति नाना अव्रताः ते अपः एव अभीति समनस इति स मनसः यं कामयेत अपशुः स्यात् इति वयस्य आह तस्य उपधायेत्युपाधाय अपस्य आह उपेति दध्यात् असं ज्ञानमित्यसं ज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति अपशुः एव भवति यं कामयेत पशुमानिति पशुमान् स्यात् इति अपस्य आह तस्य उपधायेत्युपाधाय वयस्य आह उपेति दध्यात् संज्ञानमिति संज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति पशुमानिति पशुमान् एव भवति चतस्रः पुरस्तात् उपेति दधाति तस्मात् चत्वारः रूपाणि द्वे इति शुक्ले इति द्वे इति कृष्णे इति मूर्धन्वतीरिति मूर्धन्वतीः भवन्ति तस्मात् पुरस्तात् मूर्धा पञ्च दक्षिणायां श्रोण्याम् उपेति दधाति पञ्च उत्तरस्यामित्युत्तरस्यां तस्मात् पश्चात् वर्षीयान् पुरस्तात् प्रवण इति पुरस्तात् प्रवणः पशुः बस्तः वयः इति दक्षिणे अगंसे उपेति दधाति वृष्णिः वयः इति उत्तर इत्युत्तरे अगंसौ एव प्रतीति दधाति व्याघ्रः वयः इति दक्षिणे पक्षे उपेति दधाति सिंहः वयः इति उत्तर इत्युत्तरे पक्षयोः एव वीर्यं दधाति पुरुषः वयः इति मध्ये तस्मात् पुरुषः पशूनाम् अधिपतिरित्यधिपतिः इंद्र अग्नि इति इंद्र अग्नि अव्यथमानाम् इति स्वयमातृणामिति स्वयम् आतृणाम् उपेति दधाति इंद्राग्निभ्यामिति इंद्राग्निभ्याम् वै इमौ लोकौ विधृताविति विधृतौ अनयोः लोकयोः विधृत्या इति विधृत्यै अधृता इव वै एषा यत् मध्यमा क्षितिः अन्तरिक्षम् इव वै एषा इंद्र अग्नि इति इंद्र अग्नि इति आह इंद्राग्नि इति इंद्र अग्नि वै देवानाम् ओजो भृता वित्योजः भृतौ ओजसा एव एनाम् अन्तरिक्षे चिनुते धृत्यै स्वयमातृणामिति स्वयम् आतृणाम् उपेति दधाति अन्तरिक्षं वै स्वयमातृण्येति स्वयम् आतृण्णा अन्तरिक्षम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्याम् दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निम् छिनुते स्वयमातृण्येति स्वयम् आतृण्णा भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत्सृष्ट्यै अथो इति सुवर्गस्येति सुवहागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै देवानां वै स्वर्गमिति सुवहागं लोकं यतां दिशः समिति अव्लीयन्ता ते एताः दिश्याः अपश्यन् ताः उपेति अदधता ताभिः वै ते दिशः अदृगंहन् यत् दिश्याः उपदधातीत्युपदधाति दिशाम् विधृत्या इति विधृत्यै दश प्राणभृत इति प्राणभृतः पुरस्तात् उपेति
दधाति न वा वै पुरुषे प्राणा इति प्राणाः नाभिः दशमी प्राणानिति प्राणान् एव पुरस्तात् धत्ते एतस्मात् पुरस्तात् प्राणा इति प्राणाः ज्योतिष्मतीम् उत्तमामित्युत्तमाम् उपेति दधाति तस्मात् प्राणानामिति प्राणानां वाक् ज्योतिः उत्तमेत्युत्तमा दशा उपेति दधाति दशा अक्षरेति दशा अक्षरा विराडिति विराट् विराडिति विराट् छन्दसा ज्योतिः ज्योतिः एव पुरस्तात् धत्ते तस्मात् पुरस्तात् ज्योतिः उपेति आस्महे छन्दागंसि पशुषु आजिम् अयुहूतान् बृहति उदिति अजयत् तस्मात् बार्हताः पशवः उच्यन्ते एमा छन्दः इति दक्षिणतः उपेति दधाति तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासाः पृथिवी छन्दः इति पश्चात् प्रतिष्ठित्या इति प्रतिस्थित्यै अग्निः देवता इति उत्तरत इत्युत्तरतः ओजः वै अग्निः ओजः एव उत्तरत इत्युत्तरतः धत्ते एतस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति षट्त्रिगंशतिति षट्त्रिगंशत् समिति पद्यन्ते षट्त्रिगंशदक्षरेति षट्त्रिगंशत् अक्षरा बृहति बार्हताः पशवः बृहत्या एव अस्मै पशून् अवेति रुन्धे बृहति छन्दसाम् स्वराज्यमिति स्वराज्यं परीति इयाया यस्य एताः उपधीयन्त इत्युपाधीयन्ते गच्छति स्वराज्यमिति स्वराज्यम् सप्ताबालखिल्या इति बालाखिल्याः पुरस्तात् उपेति दधाति सप्ता पश्चात् सप्ता वै शीर्षण्याः प्राणा इति प्राणाः द्वौ अवा अञ्चौ प्राणानामिति प्राणानां सवीर्यत्वायेति सवीर्यात्वाय मूर्धा असीराट् इति पुरस्तात् उपेति दधाति यन्त्रीराट् इति पश्चात् प्राणानिति प्राणान् एव अस्मै समीचः दधाति देवाः वै यत् यज्ञे अकुर्वत तत् असुराः अकुर्वत ते देवाः एताः अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अपश्यन् ताः अन्यथा अनूच्येत्यनूच्य अन्यथा उपेति अदधत तत् असुराः न अन्ववायन्नित्यनो अवायन् ततः देवाः अभवन् परेति असुराः यत् अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अन्यथा अनूच्येत्यनूच्य अन्यथा उपदधातीत्युपदधाति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवति आत्मना अपरेति अस्या भ्रातृव्यः भवति आशुः त्रिवृदिति त्रिवृत इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञमुखं वै त्रिवृदिति त्रिवृत यज्ञमुखमिति यज्ञमुखम् एव पुरस्तात् वीति यातयति व्योमेति वि ओमा सप्तदश इति सप्तादशः इति दक्षिणतः अन्नं वै व्योमेति वि ओमा अन्नं सप्तदश इति सप्तादशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते धरुणः एकविगुंश इत्येकविगुंशः इति पश्चात् प्रतिष्ठेति प्रतिष्ठा वै एकविगुंश इत्येकविगुंशः प्रतिष्ठित्या इति प्रतिस्थित्यै भान्तः पञ्चदश इति पञ्चादशः इति उत्तरत इत्युत्तरतः ओजः वै भान्तः ओजः पञ्चदश इति पञ्चादशः ओजः एव उत्तरत इत्युत्तरतः धत्ते एतस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति प्रतूर्तिरिति प्रतूर्तिः अष्टादश इत्यष्टादशः इति पुरस्तात् उपेति दधाति द्वौ त्रिवृताविति त्रिवृतौ अभिपूर्वमित्यभिपूर्वं यज्ञमुख इति यज्ञमुखे वीति यातयति अभिवर्त इत्यभिवर्तः सविगुंश इति स विगुंशः इति दक्षिणतः अन्नं वै अभिवर्त इत्यभिवर्तः अन्नं सविगुंश इति स विगुंशः अन्नं एव
दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते वर्चः द्वाविगुंशः इति पश्चात् यत् विगुंशतिः द्वे इति तेन विराजाविति विराजौ यत् द्वे इति प्रतिष्ठेति प्रतिष्ठा तेन विराजोरिति विराजो ओहो एव अभिपूर्वमित्यभिपूर्वम् अन्नाद्य इत्यन्न अद्य प्रतीति तिष्ठति तपः नवदश इति नवदशः इति उत्तरत इत्युत्तरतः तस्मात् सव्यः हस्तयोः तपस्वितर इति तपस्वीतरः योनिः चतुर्विगुंश इति चतुर्विगुंशः इति पुरस्तात् उपेति दधाति चतुर्विगुंशत्यक्षरेति चतुर्विगुंशति अक्षर गायत्री गायत्री यज्ञमुखमिति यज्ञामुखम् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति गर्भाः पञ्चविगुंश इति पञ्चविगुंशः इति दक्षिणतः अन्नं वै गर्भाः अन्नं पञ्चविगुंश इति पञ्चविगुंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते ओजः तृणव इति त्रिनवः इति पश्चात् इमे वै लोकाः तृणव इति त्रिनवः एषु एव लोकेषु प्रतीति तिष्ठति सम्भरण इति सम्भरणः त्रयो विगुंश इति त्रयः विगुंशः इति उत्तरत इत्युत्तरतः तस्मात् सव्यः हस्तयोः सम्भार्यतर इति सम्भार्यतरः कर्तुः एकत्रिगुंश इत्येका त्रिगुंशः इति पुरस्तात् उपेति दधाति वाक् वै कर्तुः यज्ञमुखमिति यज्ञामुखम् वाक् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति बर्धस्य विष्टपम् चतुस्त्रिगुंश इति चतुस्त्रिगुंशः इति दक्षिणतः असौ वै आदित्यः बर्धस्य विष्टपम् ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतः धत्ते तस्मात् दक्षिणः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः प्रतिष्ठेति प्रतिष्ठा त्रयस्त्रिगुंश इति त्रयः त्रिगुंशः इति पश्चात् प्रतिष्ठित्या इति प्रतिष्ठित्यै एनाकः षट्त्रिगुंश इति षट्त्रिगुंशः इति उत्तरत इत्युत्तरतः सुवर्ग इति सुवहागः वै लोकः नाकः सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति समष्ट्यै अग्नेः भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखम् वै अग्निः यज्ञमुखमिति यज्ञामुखम् दीक्षा यज्ञमुखमिति यज्ञामुखम् ब्रह्मा यज्ञमुखमिति यज्ञामुखम् त्रिवृदिति त्रिवृत् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयते नृचक्षसामिति नृचक्षसाम् भागः असि इति दक्षिणतः शुश्रुवागुंसः वै नृचक्षस इति नृचक्षसः अन्नं धाता जाताय एव अस्मै अन्नम् अपीति दधाति तस्मात् जातः अन्नम् अत्ति जनित्रं स्मृतं सप्तदश इति सप्तादशः स्तोमः इति आह अन्नं वै जनित्रम् अन्नं सप्तदश इति सप्तादशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते मित्रस्य भागः असि इति पश्चात् प्राण इति प्राणः वै मित्रः अपान इत्यपानः वरुणः प्राणापानाविति प्राण अपानौ एव अस्मिन् दधाति दिवः वृष्टिः वाताः स्मृताः एकविगुंश इत्येका विगुंशः स्तोमः इति आह प्रतिष्ठेति प्रतिष्ठा वै एकविगुंश इत्येका विगुंशः प्रतिष्ठित्या इति प्रतिष्ठित्यै इन्द्रस्य भागः असि इति उत्तरत इत्युत्तरतः ओजः वै इन्द्रः ओजः विष्णुः ओजः क्षत्रम् ओजः पञ्चदश इति पञ्चदशः ओजः एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वसूनां भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखम् वै वसवः यज्ञमुखमिति यज्ञामुखम् रुद्राः यज्ञमुखमिति यज्ञामुखम् चतुर्विगुंश इति चतुर्विगुंशः यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति
आदित्यानां भागः असि इति दक्षिणतः अन्नं वै आदित्याः अन्नं मरुतः अन्नं गर्भाः अन्नं पञ्चविगुंश इति पञ्चविगुंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते अदित्यै भागः असि इति पश्चात् प्रतिष्ठेति प्रतिष्ठा वै अदितिः प्रतिष्ठेति प्रतिष्ठा पूषा प्रतिष्ठेति प्रतिष्ठा त्रिनव इति त्रिनवः प्रतिष्ठित्या इति प्रतिष्ठित्यै देवस्य सवितुः भागः असि इति उत्तरत इत्युत्तरतः ब्रह्मा वै देवः सविता ब्रह्मा बृहस्पतिः ब्रह्मा चतुष्टोम इति चतुः स्तोमः ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तर इत्युत्तरः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसी तरः सावित्रवतीति सावित्रवती भवति प्रसूत्या इति प्रसूत्यै तस्मात् ब्राह्मणानाम् उदीची सनिः प्रसूतेति प्रसूता धर्त्रः चतुष्टोम इति चतुः स्तोमः इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै धर्त्रः यज्ञमुखमिति यज्ञामुखं चतुष्टोम इति चतुः स्तोमः यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति यावानां भागः असि इति दक्षिणतः मासा आह वै यावा आह अर्धमासा इत्यर्धमासाः अयावाः तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासा आह अन्नं वै यावा आह अन्नं प्रजा इति प्राजाः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते ऋभूणां भागः असि इति पश्चात् प्रतिष्ठित्या इति प्रतिष्ठित्यै विवर्त इति विवर्तः अष्टाचत्वारिगुंश इत्यष्टाचत्वारिगुंशः इति उत्तरत इत्युत्तरतः अनयोः लोकयोः सवीर्यत्वायेति सवीर्यात्वाया तस्मात् इमौ लोकौ समावद्वीर्याविति समावत् वीर्यौ यस्या मुख्यवतीरिति मुख्यावतीः पुरस्तात् उपधीयन्त इत्युपाधीयन्ते मुख्यः एव भवति यस्या अन्नवतीरित्यन्नवतीः दक्षिणतः अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्या ओजस्वतीः उत्तरत इत्युत्तरतः ओजस्वी एव भवति एति अस्या ओजस्वी जायते अर्कः वै एषः यत् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रं यत् एषा विधेति विधा यस्या मुख्यवतीरिति मुख्यावतीः पुरस्तात् उपधीयन्त इत्युपाधीयन्ते मुख्यः एव भवति एति अस्या मुख्यः जायते यस्या अन्नवतीरित्यन्नवतीः दक्षिणतः अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्या ओजस्वतीः उत्तरत इत्युत्तरतः ओजस्वी एव भवति एति अस्या ओजस्वी जायते अर्कः वै एषः यत् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रं यत् एषा विधेति विधा विधीयत इति विधीयते अर्के एव तत् अर्क्यम् अनुपीति धीयते अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या एषा विधेति विधा विधीयत इति विधीयते यः उ च एनाम् एवं वेदा सृष्टिः उपेति दधाति यथा सृष्टमिति यथा सृष्टम् एव अवेति रुन्धे न वै इदं दिवा नानक्तम् आसीत् अव्यावृत्तमित्यवि आवृत्तं ते देवाः एताः व्युष्टिरिति वि उष्टिः अपश्यन् ताः उपेति अदधता ताभिः वै ते सुवर्गमिति सुभागं लोकम् आयन्
ताः उपेति अदधता ततः वै इदं वीति औच्छत् यस्य एताः उपधीयन्त इत्युपाधीयन्ते एवीति एव अस्मै उच्छति अथो इति तमः एव अपेति हते अग्ने जातान् प्रेति नुदानः सपत्नान् इति पुरस्तात् उपेति दधाति जातान् एव भ्रातृव्यान् प्रेति नुदते सहसा जातान् इति पश्चात् जनिष्यमाणान् एव प्रतीति नुदते चतुश्चत्वारिगंश इति चतुः चत्वारिगंशः स्तोमः इति दक्षिणतः ब्रह्मवर्चसमिति ब्रह्मवर्चसं वै चतुश्चत्वारिगंश इति चतुः चत्वारिगंशः ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतः धत्ते तस्मात् दक्षिणः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः षोडशः स्तोमः इति उत्तरत इत्युत तरतः ओजः वै षोडशः ओजः एव उत्तरत इत्युत तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वज्रः वै चतुश्चत्वारिगंश इति चतुः चत्वारिगंशः वज्रः षोडशः यत् एते इति इष्टके इति उपदधातीत्युपदधाति जातान् च एव जनिष्यमाणान् च भ्रातृव्यान् प्रणुद्येति प्रानुद्या वज्रम् अनुप्रेति हरति स्तृत्यै पुरीशवतीमिति पुरीशावतीं मध्ये उपेति दधाति पुरीशं वै मध्यम् आत्मनः सात्मानमिति सा आत्मानम् एव अग्निं छिनुते सात्मेति सा आत्मा अमुष्मिन् लोके भवति यः एवं वेद एताः वै असपत्नाः नाम इष्टकाः यस्य एताः उपधीयन्त इत्युपाधीयन्ते एन अस्य सपत्नः भवति पशुः वै एषः यत् अग्निः विराज इति वीराजः उत्तमायामित्युत तमायां चित्याम् उपेति दधाति विराजमिति वीराजम् एव उत्तमामित्युत तमां पशुषु दधाति तस्मात् पशुमानिति पशुमान् उत्तमामित्युत तमां वाचं वदति दश दशेति दश दश उपेति दधाति सवीर्यत्वायेति सवीर्यात्वाया अक्ष्णया उपेति दधाति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्य इति प्रतिस्थित्यै यानि वै छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि आसन् तैः देवाः सुवर्गमिति सुवहागं लोकम् आयन् तेन ऋषयः अश्राम्यन् ते तपः अतप्यन्त तानि तपसा अपश्यन् तेभ्यः एताः इष्टकाः निरिति अमिमता एवः छन्दः वरिवः छन्दः इति ताः उपेति अदधता ताभिः वै ते सुवर्गमिति सुवहागं लोकम् आयन् यत् एताः इष्टकाः उपदधातीत्युपदधाति यानि एव छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि तैः एव यजमानः सुवर्गमिति सुवहागं लोकम् एति यज्ञेन वै प्रजापतिरिति प्रजापतिः प्रजा इति प्राजाः असृजत ताः स्तोमभागैरिति स्तोमभागैः एव असृजत यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति प्रजा इति प्राजाः एव तत् यजमानः सृजते बृहस्पतिः वै एतत् यज्ञस्य तेजः समिति अभरत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति स तेजसमिति सा तेजसम् एव अग्निं छिनुते बृहस्पतिः वै एतां यज्ञस्य प्रतिष्ठामिति प्रतिष्ठाम् अपश्यत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति यज्ञस्य प्रतिष्ठित्या इति प्रतिस्थित्यै सप्त सप्तेति सप्त सप्त उपेति दधाति सवीर्यत्वायेति सवीर्यात्वाया तिस्रः मध्ये प्रतिष्ठित्या इति प्रतिस्थित्यै रश्मिः इति एव आदित्यम् असृजत प्रेतिरिति प्र इतिः इति धर्मम् अन्वितिरित्यनु इतिः इति दिवम् सन्धिरिति सन्धिः इति अन्तरिक्षम्
प्रतिधिरिति प्रतिधिः इति पृथिवीं विष्टम्भ इति विस्तम्भः इति वृष्टिं प्रवेति प्रावा इति अहः अनुवेत्यनुवा इति रात्रिम् उषिक इति वसून् प्रकेत इति प्राकेतः इति रुद्रान् सुदीतिरिति सुदीतिः इति आदित्यान् भोजः इति पितॄन् तन्तुः इति प्रजा इति प्राजाः पृतनाशात् इति पशून् रेवत् इति ओषधीः अभिजिजित्यभिजित् असि युक्तग्रावेति युक्ता ग्रावा इन्द्राया त्वा इन्द्रं जिन्वा इति एव दक्षिणतः वज्रं परीति औहत् अभिजित्या इत्यभिजित्य ईताः प्रजा इति प्राजाः अपप्राणा इत्यपप्राणाः असृजत तासु अधिपतिरित्यधिपतिः असि इति एव प्राणमिति प्राणम् अदधात् यन्ता इति अपानमित्यपानम् संसत्प इति संसत्पः इति चक्षुः वयोधा इति वयधाः इति श्रोत्रम् ताः प्रजा इति प्राजाः प्राणतीरिति प्राणतीः अपानतीरित्यपानतीः पश्यन्तीः शृण्वतीः न मिथुनी अभवन् तासु त्रिवृदिति त्रिवृत् असि इति एव मिथुनम् अदधात् ताः प्रजा इति प्राजाः मिथुनी भवन्तीः न प्रेति अजायन्त ताः सगम्रोह इति संरोहः असि नीरोह इति निहिरोहः असि इति एव प्रेति अजनयत् ताः प्रजा इति प्राजाः प्रजाता इति प्राजाताः न प्रतीति अतिष्ठन् ताः वसुकः असि वेषष्टिरिति वेषाष्टिः असि वस्यष्टिः असि इति एव येषु लोकेषु प्रतीति अस्थापयत् यत् आह वसुकः असि वेषष्टिरिति वेषाष्टिः असि वस्यष्टिः असि इति प्रजा इति प्राजाः एव प्रजाता इति प्राजाताः येषु लोकेषु प्रतीति स्थापयति सात्मेति सा आत्मा अंतरिक्षं रोहति स प्राण इति सा प्राणः अमुष्मिन् लोके प्रतीति तिष्ठति अव्यर्धुक इत्यवि अर्धुकः प्राणापानाभ्यामिति प्राण अपानाभ्यां भवति यः एवं वेद नाकसद्भिरिति नाकसद्भिः वै देवाः सुवर्गमिति सुवहागं लोकम् आयन् तत् नाकसदामिति नाकासदाम् नाकसत्वमिति नाकसत् त्वं यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति नाकसद्भिरिति नाकसद्भिः एव तत् यजमानः सुवर्गमिति सुवहागं लोकम् एति सुवर्ग इति सुवहागः वै लोकः नाकः यस्य एताः उपधीयन्त इत्युपाधीयन्ते एन अस्मै अखं भवति यजमानायतनमिति यजमान आयतनं वै नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति आयतनमित्या आयतनम् एव तत् यजमानः कुरुते पृष्ठानां वै एतत् तेजः संभृतमिति संभृतम् यत् नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति पृष्ठानाम् एव तेजः अवेति रुन्धे पञ्चचोडा इति पञ्चचोडाः उपेति दधाति अप्सरसः एव एनम् एताः भूताः अमुष्मिन् लोके उपेति शेरे अथो इति तनूपाणीरिति तनूपाणीः एव एताः यजमानस्यायं द्विष्यात् तम् उपदधदित्युपादधत् ध्यायेत् एताभ्यः एव एनम् देवताभ्यः एति वृष्यति उत्तर इत्युत्तराः नाकसद्भ्य इति नाकसद्भ्यः उपेति दधाति यथा आजायाम् आनीयेत्य आनीय गृहेषु निषादयतीति निषादयति तादृक् एव तत् उपदधातीत्युपादधाति पृष्ठानाम् एव तेजः अवेति रुन्धे पञ्चचोडा इति पञ्चचोडाः उपेति दधाति अप्सरसः एव एनम् एताः भूताः अमुष्मिन् लोके उपेति शेरे अथो इति तनूपानीरिति तनूपानीः एव एताः यजमानस्यायं द्विष्यात् तम् उपदधदित्युपादधत् ध्यायेत् एताभ्यः एव एनम् देवताभ्यः एति वृष्यति ताजक आर्तिम् एति ऋच्छति उत्तरा इत्युत्तराः
नाकसद्भ्य इति नाकसद्भ्यः उपेति दधाति यथा आजायाम् आनीयेत्य आनीय गृहेषु निषादयतीति निषादयति तादृक् एव तत् पश्चात् प्राचीम् उत्तमामित्युत्तमाम् उपेति दधाति तस्मात् पश्चात् प्राची पत्नी अन्विति आस्ते स्वयमातृन्नामिति स्वयम् आतृन्नां च विकर्णीमिति विकर्णीं च उत्तमे इत्युत्तमे उपेति दधाति प्राण इति प्राणः वै स्वयमातृन्नेति स्वयम् आतृन्ना आयुः विकर्णीति विकर्णी प्राणमिति प्राणं च एव आयुः च प्राणानामिति प्राणानाम् उत्तमावित्युत्तमौ धत्ते तस्मात् प्राण इति प्राणः च आयुः च प्राणानामिति प्राणानाम् उत्तमावित्युत्तमौ न अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपेति दध्यात् यत् अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपदध्यादित्युपादध्यात् पशूनाम् च यजमानस्य च प्राणमिति प्राणं च आयुः च अपीति दध्यात् तस्मात् न अन्यान् उत्तरेत्युत्तरा इष्टका उपधेयेत्युपाधेया स्वयमातृन्नामिति स्वयम् आतृन्नाम् उपेति दधाति असौ वै स्वयमातृन्नेति स्वयम् आतृन्ना अमुम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्याम् दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निं छिनुते स्वयमातृन्नेति स्वयम् आतृन्ना भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत्सृष्ट्यै अथो इति स्वर्गस्येति सुभागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै एषा वै देवानाम् विक्रान्तिरिति विक्रान्तिः यत् विकर्णीति विकर्णी यत् विकर्णीमिति विकर्णीम् उपदधातीत्युपादधाति देवानाम् एव विक्रान्तिमिति विक्रान्तिम् अनुवीति क्रमते उत्तरत इत्युत्तरतः उपेति दधाति तस्मात् उत्तरत उपचार इत्युत्तरतः उपचारः अग्निः वायुमतीति वायुमती भवति समिध्या इति समिध्यै माधवायत्वा उपयामग्रेः दोषे शुक्रायत्वापयामग्रेः दोषे शुचायत्वा उपयामग्रेः दोषे नभसे त्वापयामग्रेः दोषे नभस्यायत्वा उपयामग्रेः दोषेष त्वापयामग्रेः दोष्योजत्वा उपयामग्रेः दोषि सहस्र त्वापयामग्रेः दोषि सहस्यायत्वा उपयामग्रेः दोषि तपस त्वापयामग्रेः दोषि तपस्यायत्वा उपयामग्रेः दोष्यग्नः सस्पतयत्वा इन्द्राग्ने आगग्नसुदङ्गेर्भिर्नभोवरेण्यम् अश्यपादन्धियशिता उपयामग्रेः दोषेन्द्राग्निभ्यामिन्द्राग्निभ्यां त्वेषते योनिरिन्द्राग्निभ्यां त्वा आघाय अग्निमिन्धते स्तृणन्ते बर्हिरानुषक् येषामिन्द्रो युवासखाः उपयामग्रेः दोस्यग्नेन्द्राभ्यां त्वेषते योनिरग्नेन्द्राभ्यां त्वा ओमाः सश्चर्षणे धृतो विश्वे देवास आगता दास्वाग्सो दासुषस्सुतम् उपयामग्रेः दोषि विश्वेभ्यस्त्वा देवेभ्यः येषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः विश्वे देवास आगतशृणुतामयमग्हवम् येदं बर्हिर्निषेधत उपयामग्रेः दोषि विश्वेभ्यस्त्वा देवेभ्यः येषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः
इंद्रमरुत्व इह पाहि सोम यथा सार्याते अपेपत्सुतस्य तव प्रणेहते तव शोरशर्मन्नावे वासन्ति कवयस्व यज्ञाः उपयामग्रेहे तोसेन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वाते मरुत्वन्तं वृषभं वा वृधानमकवारिन्दिव्यज्ञसाशमिन्द्रम् विश्वासाहमवसे नूतनायोग्रज्ञसाहोदामिहतज्ञो वेमा उपयामगृहे तोसेन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वात् उपयामगृहे तोऽसि मरुता ओजसे त्वा सजोषाः इन्द्रसगणो मरुद्भ्यः सोमं व्यववृत्रः शोरविद्वान् जहि शत्रो ज्ञरपमृधो नुतस्वाभयं कृणहि विश्वतोः नः उपयामगृहे तोऽसीन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वात् महा इन्द्रो नृपदाचर्षणिप्रा उदद्विबर्हा अमिनः सहोभिः अस्मद्यग्वावृधे वीर्यायोरुपृथः सुकृतः कर्तृभर्भूत् उपयामगृहे तोऽसि महेन्द्रायत्वेषते योनिर्महेन्द्रायत्वा महा इन्द्राय ओजसा पर्जन्यो वृष्टिमा इव स्तोमेर्वत्सस्य वावृधे उपयामगृहे तोऽसि महेन्द्रायत्वेषते योनिर्महेन्द्रायत्वा कदाचन स्तरेरसिनेन्द्रसश्चसि दासुषे उपोपेन्नमघवन्भूय इन्नुते दानं देवस्य पृच्छत आदित्येभ्यस्त्वा कदाचन प्रयुज्यस्युभे निपासि जन्मने तुरेयादित्यसवानन्द इन्द्रियमातस्था अमृतं दिव्यादित्येभ्यस्त्वा यज्ञो देवानां प्रत्येते सुम्नमादित्यासो भवता मृळयन्तः आवोर्वाचेः सोमतर्वावृत्यादग्रहोश्चद्यावारिभो वित्तरासादादित्येभ्यस्त्वा निवस्वाम् आदित्यैषते सोमपेथस्तस्मिन् मत्स्वा श्रदस्मै नरो वचसे दधातनयदाशीर्दा दम्पाते वाममश्नुतः पुमान् पुत्रो जायते विन्दते वस्पथा विश्वाः रपयेधते गृहे वाममद्य सावितर्वाममुष्व दिवे दिवे वाममस्मभ्यग्सावीः वामस्य हि क्षयस्य देवभूरेरया धिया वामभाजस्यामाम् उपयामगृहे तोऽसि सावित्रोऽसि च नोधाश्च नो मयि देहि जिन्वायज्ञं जिन्वायज्ञपाद्यं भगाय सवित्रे त्वा उपयामगृहे तोऽसि सुशर्मासि सुप्रतिष्ठानो बृहदुक्षाय नमः विश्वेभ्यस्त्वा देवेभ्य एषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहे तोऽसि बृहस्पते सुतस्य ते देवसोमा इंद इन्द्रियावतः पत्न्येवतो ग्रहां हृध्यासम्
అహం పరస్తాదహమవస్తాద్యదంతరిక్షం తదో మే పితాసా అహజ్ఞసూర్యమభయతో దదర్శాకం దేవానాం పరమం గుహాయత్ అగ్నే వాక్పత్నే సజోర్దేవేన త్వష్ట్రా సోమం పిబస్వాహా ప్రజాపతిర్వృషాసిరేతో ధారేతో మయే దేహి ప్రజాపతేస్తే వృష్ణోరేతో ధసోరేతో ధామశీయ ఉపయామగృహేతోసి హరిరసి హార్యో జనో హరిభ్యాం త్వా హర్యో అర్ధనాస్థసహసో మా ఇంద్రాయ యస్తే దేవ సోమా శ్వశనర్భక్షో యోగోసనే తస్యాద ఇష్టయజుషస్తుతస్తోమస్య సస్తోక్తస్యోపాహోత ఉపాహోతస్య భక్షయామి యోక్షాహి కేశినా హరే వృషానా కక్ష్యప్రా అథాన ఇంద్ర ఓం నమః కళ్యాణకన్యకాయై నమో నమః. శుద్ధలక్ష్మ్యై బుద్ధిలక్ష్మ్యై వరలక్ష్మ్యై నమో నమః. నమస్తే సౌభాగ్యలక్ష్మ్యై మహాలక్ష్మ్యై నమో నమః. వచోలక్ష్మ్యై కావ్యలక్ష్మ్యై గానలక్ష్మ్యై నమో నమః. నమస్తే శృంగారలక్ష్మ్యై మహాలక్ష్మ్యై నమో నమః. అమ్మవారు శుద్ధం బుద్ధం ముక్తం అనేటువంటి పరమాత్మ లక్షణాలను పెంపొందించుకునేటట్టుగా భక్తులను ఆశీర్వదిస్తూ శుద్ధస్వరూపుడు బుద్ధస్వరూపుడు ముక్తస్వరూపుడైనటువంటి పరమాత్మని తెలియజేసేటువంటి చిహ్నంగా అమ్మవారు శుద్ధలక్ష్మి అని చెప్పబడుతున్నారు. అత్యంత పరిశుద్ధమైనటువంటి పరమాత్మ స్వరూపాన్ని తెలియజేసేటువంటి లక్ష్మి శుద్ధలక్ష్మి. అలాగే పరమాత్మను బుద్ధిశక్తితో మనస్సుతో పట్టుకోవడానికి వీల్లేదంటుంది. కానీ అదే ఉపనిషత్తులు చక్కగా చెబుతుంది. మనసైవానుద్రష్టవ్యం యతో వాచో నివర్తంతే అప్రాప్య మనసా సహ. మనస్సు మాట కూడా బయలుదేరి ఏ పరమాత్మను తెలుసుకోలేక వెనక్కు వచ్చిందో ఆ కారణం చేత పరమాత్మ అతీంద్రియుడు, మనస్సు చేత కూడా గ్రహింపనివాడు, గ్రహింపలేనివాడు అని. మరి అట్లయితే ఎట్లా అంటే మరి యాజ్ఞవల్క్యాది మహర్షులు చెప్పారే స్వామిని ఆత్మదర్శనం చేయమన్నారే, పరమాత్మ దర్శనం అంటే అప్పుడు చెబుతారు ఏకాగ్రమైన మనస్సు మాత్రమే తెలుసుకోవడానికి వీలవుతుంది. వ్యగ్రమైన మనస్సుతో పరమాత్మను తెలుసుకోలేడు. ఆ కారణం చేత పరమాత్మ అతీంద్రియుడు. వ్యగ్రమైన అనేక దారులలో పరిగెత్తేటువంటి మనస్సు పరమాత్మను తెలుసుకోలేదు. కాబట్టి అటువంటిది మనసైవానుద్రష్టవ్యం, మనస్సు చేతనే మాత్రమే తెలుసుకోదగిన పరమాత్మ పరబ్రహ్మస్వరూపమని చెబుతుంది. అందుకనే అలా తెలుసుకోవడానికి పనికొచ్చే శక్తి బుద్ధిశక్తి. ఆ బుద్ధిశక్తే బుద్ధిలక్ష్మి అని చెప్పబడుతుంది. అటువంటి బుద్ధిలక్ష్మిగా శుద్ధలక్ష్మిగా వరలక్ష్మిగా ఎవరైతే ఉన్నారో అమ్మా అటువంటి మీకు నమస్సుమాంజలు. సౌభాగ్యలక్ష్మిగా ప్రకాశించే మహాలక్ష్మి మీకు నమస్సుమాంజలు అంటూ అదిగో అమ్మవారిని పరమాత్మ యొక్క సంకల్పానుసారం మాంగళ్య స్వరూపంలో చక్కగా అర్చిస్తూ ఉన్నారు. అమ్మవారు అనేక రూపాలతో స్వరూపం ఒకటే అనేక రూపాలతో తాను ఇక్కడ కనబడుతుంది. అందుకనే వచోలక్ష్మి, కావ్యలక్ష్మి, గానలక్ష్మి. ఎవరైతే మాట్లాడేటువంటి శక్తి కలిగిన వారిలో వచోలక్ష్మిగా ఉన్నది. కావ్యం రచించేటువంటి కవుల దగ్గర కావ్యలక్ష్మిగా. పరమాత్మ యొక్క స్వరూపమే కావ్యం. కవి అంటే పరమాత్మ అని అర్థం. అందుకని కవి పురాణం అనుశాసితారం. అనుశాసనం చేసేటువంటి వాడు,
ప్రాచీనమైనటువంటి వాడు, పరమాత్మకు కవి అని పేరు. అందుకని అటువంటి ఆ కవిని చూపించేటువంటి లక్ష్మి కావ్యలక్ష్మి. కాబట్టే వచోలక్ష్మిగా, కావ్యలక్ష్మిగా, నిరంతరం సామగాన ప్రియుడైనటువంటి ఆ పరమాత్మను సూచించేటువంటి లక్ష్మి కాబట్టి గానలక్ష్మి అని, సామగానం అని చెప్పబడేటువంటి ఆ పరమాత్మ స్వరూపాన్ని తెలియజేసేటువంటి లక్ష్మి గానలక్ష్మిగా. కాబట్టి ఏతావత వచోలక్ష్మి, కావ్యలక్ష్మి, గానలక్ష్మిగా ఎవరైతే ప్రకాశిస్తున్నారో అటువంటి మహాలక్ష్మి మీకు నమస్సుమాంజలులమ్మ. శృంగారలక్ష్మిగా స్వామివారి హృదయంలో ప్రకాశించేటువంటి మహాలక్ష్మి మీకు నమస్సుమాంజలు అని అంటూ అది ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तां श्रेयोऽवसीय आयत्सम्भूतं भूतं चित्रकेतुः प्रभानाभान् सम्भान् ज्योतिष्मादिस्तेजस्वानाथभग्यस्तपन्नभितपन्न रोचनो रोचमानः शोभनः शोभमानः कल्याणः
यस्य केतवो विरश्मयो जनां अणो भ्राजन्त अग्नयो यथा उपयामगृहीतोऽसि सूर्यः यत्त्वां भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् उदुत्यञ्जातवेदसं देवं वाहन्ति केतवः दृशे विश्वाय सूर्यम् उपयामगृहीतोऽसि सूर्यः यत्त्वा भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् चित्रं देवानामुदगादनेः कञ्चक्षुर्षु मित्रस्य वरुणस्य अग्नेः आप्राद्या वा पृथिवी अन्तरिक्षज्ञसूर्य आत्मा जगतस्तस्तुषश्च उपयामगृहीतोऽसि सूर्यः यत्त्वा भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् विना इन्द्रमृधो जहिनी च यच्छावृतन्युतः यो अस्मान् अभिदा सत्यधरङ्गमयतमः उपयामगृहीतोऽसीन्द्रायत्वा विमृध येषते योनिरिन्द्रायत्वा विमृधे ॐ पूर्णाहुतिमुत्तमां जहाति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा అతివ జౌవనమురాయలకు పెట్టని కోట
यौवनमो